ॐ ह्रां ह्रीं रौं शः सूर्याय नमः। आज आप दिव्य शूर सहस्त्रनाम स्तोत्र श्रवण करने जा रहे हैं। भगवान शूर का यह स्तोत्र शूर भगवान की कृपा प्राप्ति के लिए विशेष माना जाता है। इस स्तोत्र का पाठ करने से या श्रवण करने से समस्त प्रकार की नकारात्मक ऊर्जाएं दूर होती हैं, दारिद्रता का नाश होता है, रोग व्याधि संकट कष्ट विघ्न विपत्ति समाप्त हो जाते हैं। यह स्तोत्र जो व्यक्ति पाठ करता है या श्रवण करता है उसके शरीर पर और चेहरे पर एक विशेष तेज की प्राप्ति होती है। इस तेज के प्रभाव से हर जगह मान सम्मान मिलता है और मान सम्मान मिलने के साथ साथ समस्त प्रकार के शत्रुओं के ऊपर विजय की भी प्राप्ति होती है। चलिए श्रवण करते हैं भगवान शूर का यह दिव्य स्तोत्र, क्योंकि भगवान शूर ग्रहों के राजा माने जाते हैं और जब भगवान शूर का यह स्तोत्र हम पाठ करते हैं या श्रवण करते हैं तो भगवान शूर की कृपा मिलती है, जिससे समस्त प्रकार के ग्रहों की भी कृपा मिलने लगती है, समस्त प्रकार की ग्रह बाधा शांत हो जाती है। चलिए श्रवण करते हैं भगवान शूर का दिव्य स्तोत्र और भगवान शूर की कृपा की प्राप्ति करते हैं। ओम श्री सूर्याय नमः। ओम श्री सूर सहस्रनाम स्तोत्रम शतानीकौवाच नाम्नां सहस्रम सवितुः श्रोतुमिच्छामि हे द्विज येन ते दर्शनं यातः साक्षाद्देवो दिवाकरः सर्वमङ्गलमङ्गल्यं सर्वपापप्रणाशनं स्तोत्रमेतन्महापुण्यं सर्वोपद्रवनाशनं न तदस्ति भयं किञ्चित् यदनेन न नश्यति ज्वराद्यैर्मुच्यते राजन् स्तोत्रेऽस्मिन् पठिते नरः अन्ये च रोगाः शाम्यन्ति पठतः शृण्वतस्तथा सम्पद्यन्ते यथा कामाः सर्व एव यथेप्सिताः य एतदादितः श्रुत्वा संग्रामं प्रविशेन्नरः स जित्वा समरे शत्रुनभ्येति ग्रहमच्छतः बन्ध्यानां पुत्रजननं भीतानां भयनाशनं भूतिकारिदरिद्राणां पुष्ठीनां परमौषधं बालानां चैव सर्वेषां ग्रहरक्षो निवारणं पठति संयतो राजन् स श्रेयः परमाप्नुयात् स सिद्धः सर्वसङ्कल्पः सुखमत्यन्तमश्नुते धर्मार्थिभिर्धर्मलुब्धैः सुखाय च सुखार्थिभिः राज्याय राज्यकामैश्च पठितव्यमिदं नरैः विद्यावहं तु विप्राणां क्षत्रियाणां जयावहं पशवावहं तु वैश्यानां शूद्राणां धर्मवर्धनं पठतां शृण्वतामेतत् भवतीति न संशयः तच्छृणुष्व नृपश्रेष्ठ प्रयतात्मा ब्रवीमि ते नाम्नां सहस्रं विख्यातं देवदेवस्य भास्वतः ओमस्य श्रीसूरसहस्रनामस्तोत्रस्य भगवान् वेदव्यास ऋषिः अनुष्टुप् छन्दः सविता देवता सकलाभीष्टसिद्ध्यर्थे जपे विनियोगः ध्यानं देयः सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासनसन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्यमय वपुर्धृतशङ्खचक्रः स्तोत्रम् ॐ विश्वविद विश्वजित्कर्ता विश्वात्मा विश्वतो मुखः विश्वेश्वरो विश्वयोनिर्नियतात्मा जितेन्द्रियः कालाश्रयः कालकर्ता कालः कालनाशनः महायोगी महासिद्धिर्महात्मा सुमहाबलः प्रभुर्विभुर्भूतनाथो भूतात्मा भुवनेश्वरः भूतभव्यो भावितात्मा भूतान्तःकरणं शिवः शरण्यः कमलानन्दो नन्दनो नन्दवर्धनः वरेण्यो वरदो योगी सुसंयुक्तः प्रकाशकः प्राप्तयानः परप्राण
मनः पूतात्मा प्रयतः प्रियः नयः सहस्रपात् साधुर्दिव्यकुण्डलमण्डितः अभ्यङ्गधारी धीरात्मा सविता वायुवाहनः समाहितमतिर्दाता विधाता कृतमङ्गलः अपरदीकल्पपादरुद्रः सुमना धर्मवत्सलः क्षमायुक्तो विमुक्तात्मा कृतात्मा कृतिनाम्बरः अविचिन्त्य वपुः श्रेष्ठो महायोगी महेश्वरः कान्तः कामारिरादित्यो नियतात्मा निराकुलः कामः कारुणिकः कर्ता कमलाकरबोधनः सप्तसप्तिरचिन्त्यात्मा महाकारुणिकोत्तमः सञ्जीवनो जीवनाथो जयो जीवो जगत्पति अयुक्तो विश्वनिलयः संविभागी वृषध्वजः वृषाकपिः कल्पकर्ता कल्पान्तकरणो रविः एकचक्ररथो मौनी सुरथो रथिनाम्बरः शक्रोधनो रश्मिमाली तेजोराशिर्विभावसुः दिव्यकृद्दिनकृद देवो देवदेवो दिवस्पति दीननाथो हरो लोहोता दिव्यबाहुर्दिवाकरः यज्ञो यज्ञपतिः पूषा स्वर्णरेता परावरः परापरज्ञास्तरणी रंसुमाली मनोहरः प्राज्ञः प्राज्ञपतिः सूर्यः सविता विष्णुरंसुमान् सदा गतिर्गन्धवहो विहितो विधिरासुगः पतङ्गः पतगः स्थाणुर्विहङ्गो विहगोवरः हर्यस्यो हरिता स्वश्च हरिदस्यो जगत्प्रियः त्र्यम्बकः सर्वदमनो भावितात्मा विषग्वरः आलोककृल्लोकनाथो लोकालोकनमस्कृता कालः कल्पान्तको वह्निः तपनः सम्प्रतापनः विलोचनो विरूपाक्षा सहस्राक्षा पुरन्दरः सहस्ररश्मिर्मिहिरो विविधाम्बरभूषणः खगः प्रतर्दनो धन्यो हयगो वाग्विशारदः श्रीमान् शिशिरो वाग्मी श्रीपतिः श्रीनिकेतनः श्रीकण्ठः श्रीधरः श्रीमान् श्रीनिवासो वसुप्रदः कामचारी महामायो महोग्रो विदितामयः तीर्थक्रियावान् शुनयो विभक्तो भक्तवत्सलः कीर्ति कीर्तिकरो नित्यः कुण्डली कवचीरथी हिरण्यरेता सप्तास्वः प्रयतात्मा परन्तपः बुद्धिमानमरश्रेष्ठो रोचिष्णुः पाकशासनः समुद्रो धनदो धाता मान्धाता कस्मलापः तमोघ्नो ध्वान्तः वह्निर्भूतान्तः करणो गुहा पशुमान् प्रयतानन्दो भूते सह श्रीमताम्बरः नित्योदितो नित्यरथः सुरेशः सुरपूजिता अजितो विजितो जेता जङ्गमस्थावरात्मकः जीवानन्दो नित्यगामी विजेता विजयप्रदः परजन्योऽग्निः स्थितिः स्थेयः स्थविरोध निरञ्जनः प्रद्योतनोरथारूढः सर्वलोकप्रकाशकः ध्रुवो मेषी महावीर्यो हंसः संसारतारकः सृष्टिकर्ता क्रियाहेतुर्मार्तण्डो मरुतां पतिः मरुत्वान् दहनस्त्वष्टा भगो भर्गोर्यमा कपिः वरुणेशो जगन्नाथः कृतकृत्यः सुलोचनः विवस्वान् भानुमान् कार्यः कारणस्तेजसां निधिः असङ्गगामीति गमांसुर घरमांसुरदीप्ति दीधितिः सहस्रदीधितिर्व्रधनः सहस्रांसुरदिवाकरः गभस्तिमान् दीधीति मानसृग्वी मणिकुलद्युतिः भास्करः सुरकार्यज्ञः सर्वगस्तीक्ष्णदीधितिः सुरज्येष्ठः सुरपतिर्बहुज्ञो वचसां पतिः तेजो निधिर्बृहत्तेजा बृहत्कीर्तिर्बृहस्पति अहिमानूर्जितो धीमा नामुक्तः कीर्तिवर्धनः महावैद्यो गणपतिर्धनेशो गणनायकः तीव्रः प्रतापनस्तापि आपनो विश्वतापनः कार्तस्वरो ऋषिकेशः पद्मानन्दोति निन्दितः पद्मनाभोऽमृताहारः स्थितमान् केतुमान्नभः अनाद्यन्तोच्युतो विश्वो विश्वामित्रो घ्रणिर्विराट् आमुक्तकवचो वाग्मी कञ्चुकी विश्वभावनः अनिमित्तगतिः श्रेष्ठः शरण्यः सर्वतोमुखः विगाही वेणुरसः समायुक्तः समाक्रतुः धर्मकेतुर्धर्मरतिः संहरता संयमो यमः प्रणतार्तिहरो वायुः सिद्धिकार्यो जनेश्वरः नभो विगाहनः सत्या सवितात्मा मनोहरः हरिर्हरो वायुः
वायु ऋतुः कालानलद्दिति सुखसेभ्यो महातेजा जगतामेक कारणं महेन्द्रोऽभिष्टुता स्तोत्रम् स्तुति हेतु प्रभाकरः सहस्रकरयायुष्मानो गदा सुखदा सुखी व्याधिहा सुखदा सौख्यं कल्याणं कलताम्बरा आरोग्य कारणं सिद्धिर्वृद्धिर्बृहस्पति हिरण्यरेताय आरोग्यं विद्वान् ब्रध्नो बुधो महान् प्राणवान् धृतिमान् धर्मो धर्मकर्ता रुचिप्रदा सर्वप्रियः सर्वसः सर्वशत्रुविनाशनः प्रांसुरविद्युतनोद्युतः सहस्रकिरणः कृति केयूरीभूषणोद्भासी भाषितो भासनो नलः शरण्यार्तिहरो होता खद्योतः खगसत्तमा सर्वद्युतो भवद्युतः सर्वदुतिकरो मतः कल्याणः कल्याणकरः कल्यः कल्यकरः कविः कल्याणकृत् कल्यवपुः सर्वकल्याणभाजनं शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रशमप्रियः उदारकरमासुनयः शुभर्चः वर्चसोज्ज्वलः वर्चस्वी वर्चसामी त्रैलोक्येशो वशानुगः तेजस्वी सुयसा वर्ष्मि वर्णाध्यक्षो बलिप्रियः यशस्वी तेजो निलयः तेजस्वी प्रकृतिस्थितः आकाशगः शीघ्रगतिरासुगो गतिमान् खगः गोपतिर्ग्रहदेवेशो गोमानेकः प्रभञ्जनः जनिता प्रजनो जीवो दीपः सर्वप्रकाशकः सर्वसाक्षी योगनित्यो नभस्वान् सुरान्तकः रक्षोघ्नो विघ्नशमनः किरीटी सुमनः प्रियः मरीचिमाली सुमति कृताभिख्या विशेषकः शिष्टाचारः शुभाचारः स्वचाराचार तत्परः मन्दारो माठरो वेणु सुधापः श्यामापतिर्गुरुः सुविशिष्टो विशिष्टात्मा विधेयो ज्ञानशोभनः महाश्वेतः प्रियो गेयः सामगो मोक्षदायकः सर्ववेद प्रगीतात्मा सर्ववेदलयो महान् वेदमूर्तिर्चतुर्वेदो वेदभृद्वेद पारगः क्रियावान् नसितो जिष्णुर्वरीयान् सुरवरप्रदः व्रतचारी व्रतधरो लोकबन्धुरलङ्कृतः अलङ्कारोच्छरो वेद्यो विद्यावान् विदिताशयः आकारो भूषणो भूष्यो भूष्णुर्भुवन पूजितः चक्रपाणिर्ध्वजधरः सुरेशो लोकवत्सलः वाग्मिर्पतिर्महाबाहु प्रकृतिर्विकृतिर्गुणः अन्धकारापः श्रेष्ठो युगावरतो युगादिकृत् अप्रमेयः सदा योगी निरहङ्कार ईश्वरः शुभप्रदः शुभाशास्ता शुभकर्मा शुभप्रदः सत्यवान् श्रुतिमानुच्चये नकारो वृद्धिदो नलः बलभृद्बलदो बन्धुर्मतिमान् बलिनाम्बरः अनङ्गो नागराजेन्द्रः पद्मयोनिर्गणेश्वरः संवत्सर ऋतुर्नेता कालचक्रप्रवर्तकः पदमेच्छलः पद्मयोनि प्रभावान् मरः प्रभुः सुमूर्तिः सुमतिः सोमो गोविन्दो जगदादिजः पीतवासा कृष्णवासा दिगवासास्त्विन्द्रियातिगः अतीन्द्रियोऽनेकरूपः स्कन्धः परपुरञ्जयः शक्तिमान् जलधृग्भास्वान् मोक्षहेतुरयो निजः सर्वदर्शी जितादर्शो दुःस्वप्ना शुभनाशनः मङ्गल्यकरता तरणिर्वेगवान् कश्मलापः स्पष्टाक्षरो महामन्त्रो विशाखो यजनप्रियः विश्वकर्मा महाशक्तिर्दुतिरीशो विहङ्गमः विचक्षणो दक्ष इन्द्रः प्रत्यूषः प्रियदर्शनः अखिन्नो वेदनिलयो वेदविद्विदिताशयः प्रभाकरो जितरिपुः सुजनो ऋणसारथि उनाशीशुरतः स्कन्धो महितोऽभिमतो गुरुः ग्रहराजो ग्रहपतिर्ग्रहनक्षत्रमण्डलः भास्करः सततानन्दो नन्दनो नरवाहनः मङ्गलूथ मङ्गलवान् माङ्गल्यो मङ्गलावः मङ्गलचारुचरितः शीर्णः सर्वव्रतो व्रती चतुर्मुखः पद्ममाली पूतात्मा प्रणतार्तिः अकिञ्चनः सतामीशो निर्गुणो गुणवान् शुचिः सम्पूर्णः पुण्डरीकाक्षो विधेयो योग तत्परा सहस्रांशु क्रतुमतिः सर्वज्ञः सुमतिः सुवाहनो माल्यदामा कृताहारो हरिप्रियः ब्रह्म
ब्रह्मा प्रचेता प्रथिता प्रयतात्मा स्थिरात्मकः शतबिन्दुः शतमुखो गरीयाननलप्रभा धीरो महत्तरो विप्रः पुराणपुरुषोत्तमः विद्या राजाधिराजो हि विद्यावान् भूतिदः स्थितः अनिर्देश्य वपुः श्रीमान् विपाप्मा बहुमङ्गलः स्वस्थितः सुरथः स्वर्णो मोक्षदो बलिकेतनः निर्द्वन्द्वो द्वन्द्वः स्वर्गः सर्वगः सम्प्रकाशकः दयालुः सूक्ष्मधीः शान्ति क्षेमा क्षेमस्थितिः प्रियः भूधरो भूपतिर्भक्तः पवित्रात्मा त्रिलोचनः महावराः प्रियकृतदाता भोक्ता भयप्रदा चक्रवर्ती धृतिकरः सम्पूर्णोऽथ महेश्वरः चतुर्वेदधरो चिन्त्यो विनिन्द्यो विविधासनः विचित्ररथ एकाकी सप्तसप्तिः परापरः सर्वोदधिस्थितिकरः स्थितिस्थेयः स्थितिप्रियः निष्कलः पुष्कलो विभुर्वसुमान् वासवप्रियः वसुमान् वासवस्वामी वसुधामा वसुप्रदा बलवान् ज्ञानवान् तत्त्वार्मोङ्कारस्त्रिषु संस्थितः सङ्कल्पयो निर्दिनकृत् भगवान् कारणापः नीलकण्ठो धनाध्यक्ष चतुर्वेद प्रियं वदा वसटकारोद्गाता होता स्वाहाकारो हुताहुतिः जनार्दनो जनानन्दो नरो नारायणोऽम्बुदा सन्देहनाशनो वायुर्धन्वीसुरनमस्कृता विग्रही विमलो बिन्दुर्विशोको विमलद्युति द्युतिमान् द्योतनो विद्युत् विद्यावान् विदितो बलि धर्मदो हिमदोहासा कृष्णपरमासुताजिता सावित्री भावितो राजा विश्वामित्रो घृणिर्विराट् सप्तार्चिः सप्ततुरगा सप्तलोक नमस्कृता सम्पूर्णोऽथ जगन्नाथः सुमनाः शोभनप्रिया सर्वात्मा सर्वकृत्सृष्टि शक्तिमान् सप्तमी प्रिया सुमेधा मेधिको मेध्यो मेधावी मधुसूदनः अंगिरः पतिः कालज्ञो धूमकेतुः सुकेतनः सुखी सुखप्रदः सौख्य कान्तिः कान्तिप्रियो मुनिः सन्तापनः सन्तपन् तपस्तपसां पतिः उमापतिः सहस्रांशु प्रियकारी प्रियङ्करः प्रीतिर्विमन्युरम्भोत्थः खञ्जनो जगतां पतिः जगत्पिता प्रीतमनाः सर्वः सर्वो गुहोचलः सर्वगो जगदानन्दो जगन्नेता सुरारिः श्रेयः श्रेयस्करो ज्यायान् महानुत्तमोदभवः उत्तमो मेरुमेयोथो धरणो धरणीधरः धराध्यक्षो धर्मराजो धर्माधर्म प्रवर्तकः रथाध्यक्षो रथगति तरुणस्तनीतो नलः उत्तरोनुत्तरस्तापि अवाक्पतिरपाम्पति पुण्यसङ्कीर्तनः पुण्यो हेतुर्लोकत्रयाश्रयः स्वरभानुर्विगतानन्दो विशिष्टोत्कृष्टकर्मकृत् व्याधिप्रणाशनः क्षेमः शूरः सर्वजिताम्बरः एकरथो रथाधीशः पिता शनैश्चरस्य हि वैवस्वत गुरुर्मृत्युर्धर्मनित्यो महाव्रतः प्रलम्ब हारसञ्चारी प्रद्योतो द्योतितानलः सन्तापहृत परो मन्त्रो मन्त्रमूर्तिर्महाबलः श्रेष्ठात्मा सुप्रियः शम्भुर्मरुतामीश्वरेश्वर संसारगतिविच्छेता संसारणोऽवतारकः सप्तजीवा सहस्रार्ची रत्नगर्भो पराजिता धर्मकेतुरमेयात्मा धर्माधर्मवरप्रदः लोकसाक्षी लोकगुरु लोकेशश्चण्डवाहनः धर्मयूपो यूपवृक्षो धनुष्पाणिर्धनुर्धरः पिनाकधृङ्महोत्साहो महामायो महासनः वीरः शक्तिमतां श्रेष्ठः सर्वशस्त्रभृताम्बरः ज्ञानगम्यो धुराराध्यो लोहिताङ्ग्यो विवर्धनः खगोन्धो धर्मदो नित्यो धर्मकृच्चित्रविक्रमः भगवानात्मवान् मन्त्रक्षरो नीललोहितः एकोनेकस्त्रयीकालः सविता समितिञ्जयः सार्ङ्गधन्वानलो भीमः सर्वप्रहरणायुधः सुकर्मा परमेष्ठी च नाकपाली दिवि स्थितः मदान्यो वासुकीर्वैद्य
आत्रेयोऽथ पराक्रमः द्वापरः परमोदारः परमो ब्रह्मचर्यवान् उदीच्य वेशो मुकुटे पद्महस्तो हिमांशुभृत् सितः प्रसन्नवदनः पदमोदरनीभाननः सायं दिवा दिव्यवपुर निर्देशो महालयः महारथो महानीशः शेषः सत्त्वरजस्तमः धृतात् पत्रप्रतिभो विमर्शि निर्णयः स्थितः अहिंसकः शुद्धमति रद्वितीयो विवर्धनः सर्वदो धनदो मोक्षो बिहारी बहुदायकः चारुरात्रिहरो नाथो भगवान् सर्वगोव्ययः मनोहर वपुः शुभ्रः शोभनः सुप्रभावनः सुप्रभावः सुप्रतापः सुनेत्रो दिगे विदक्पतिः राज्ञी प्रियः शब्दकरो गृहे सस्तिमिरापः सैङ्गिके हरिपुरदेवो वरदो वरनायकः चतुर्भुजो महायोगी योगीश्वर पतिस्तथा अनादिरूपोदितिजो रत्नकान्ति प्रभामयः जगत्प्रदीपो विस्तीर्णो महाविस्तीर्णमण्डलः एकचक्ररथः स्वर्ण शरीर धृक निरालम्बो गगनको धर्म कर्म प्रभाव धर्मात्मा कर्मणां साक्षी प्रत्यक्ष परमेश्वरः मेरुसेवी सुमेधावी मेरु रक्षा करो महान् आधारभूतो रतिमान् तथा च धन धान्य कृत पाप संताप हरता च मनोवाञ्छितदायका रोगहरता राज्यदायी रमणीय गुणोन्द्रणी कालत्रयानन्तरूपो मुनिवृन्द नमस्कृता सन्ध्याया रागकरः सिद्धः सन्ध्याया वन्दन वन्दितः साम्राजदान निरतः समाराधनतो सवान् भक्त दुःख क्षय करो भवसागर तारकः भयापहरता भगवान् प्रमेय पराक्रमः मनुस्वामी मनुपतिर्मान्यो मनवन्तराधिपः फलश्रुतिः एतत्ते सर्वमाख्यातं यनमां त्वं परिप्रक्षसि नाम्नां सहस्रं सवितुः पाराशर्यो यदाह मे धन्यं यशस्यमायुष्यं दुःख दोस्वप्ननाशनं बन्धमोक्षकरं चैव भानुर्नामानुकीर्तनात् यस्तिदं शृणुयान्नित्यं पठेद वा प्रयतो नरः अक्षयं सुखमन्नाद्यं भवेत् तस्योपसाधितं नृपाग्नितस्करभयं व्याधितो न भयं भवेत् विजयी च भवेन्नित्यमाश्रयं परमाप्नुयात् कीर्तिमान् सुभगो विद्वान् सुखी प्रियदर्शनः जीवेद्वर्षशतायुश्च सर्वव्याधिर्विवर्जितः नाम्नां सहस्रमिदमंसुमतः पठेति यः प्रातः शुचिर्नियमवान् सुसमृद्धियुक्तः दूरेण तं परिहरन्ति सदैव रोगा भूता सुपर्णमिव सर्वमहोरगीन्द्राः ॐ श्री भविष्यपुराणे सप्तमकल्पे श्रीभगवत् सूर्यस्य सहस्रनाम स्तोत्रं सम्पूर्णम् ॐ सूर्याय नमः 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 ॐ सूर्याय नमः।